श्री राम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो नमः। आचार्य द्वितीय वर्षीयाणां छात्राणां कृते पुनः एकवारं वाक्यपदीयस्य ब्रह्मकाण्डस्य पंचमं श्लोकम् आदाय अहं भवतां समेषां समक्षं समुपस्थितः। इयम् आचार्य द्वितीय वर्षस्य तृतीया कक्षा वर्तते। अस्यां तृतीयायां कक्षायां भवतां समेषां स्वागतम्। इतः पूर्वं भवन्तः सप्तब्रह्मणः स्वरूपम् अधीतम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरम् एकमेव यदाम्नातं भिन्नं शक्तिपपाश्रयात् अपृथक्त्वेऽपि शक्तिभ्यः पृथक्त्वेनैव वर्तते। अध्याहितकलां यस्य कालशक्तिमुपाश्रिता जन्मादयो विकारा षड् भावभेदस्य योनयः एकस्य सर्वबीजस्य यस्य चीयमनेकधा भोक्तृभोक्तव्यरूपेण भोगरूपेण च स्थितिः इति चतुर्भिः श्लोकैः सप्तब्रह्मणः स्वरूपं प्रतिपादितं। तत्सम्यक् भवन्तः अधीतवन्तः। इदानीं प्रश्नः भवति यत् सप्त ब्रह्मणः प्राप्त्युपायः कः वर्तते। सप्तस्वरूप प्रतिपादनेन तस्य प्राप्तिर्भविष्यति इत्येवं तु नास्ति। तर्हि सप्तब्रह्मणः प्राप्तिः का अस्ति, सप्तब्रह्मणः प्राप्तिः कथं भविष्यति इति जिज्ञासा निराकरणाय भर्तृहरिः वाक्यपदीयस्य ब्रह्मकाण्डस्य पंचमे श्लोके उत्तरं ददाति। पंचमेन श्लोकेन उत्तरयति भर्तृहरिः। कस्य सः पंचमः श्लोकः? तर्हि प्राप्त्युपायोऽनुकारश्च तस्य भेदो महर्षिभिः एकोप्यनेकभर्तमेव समाम्नातः पृथक् पृथक्। तस्य प्राप्त्युपायोऽनुकारश्च तस्य अर्थात तस्य सप्तब्रह्मणः। तस्य सप्तब्रह्मणः कीदृशस्य सप्तब्रह्मणः? तर्हि उत्पत्ति विनाशरहितस्य वर्धनशीलस्य अक्षरस्य व्यापकस्य सजातीय विजातीय स्वगत भेद शून्यस्य सप्तब्रह्मणः तस्य इत्यस्य अयमर्थः। तस्य सप्तब्रह्मणः सजातीय विजातीय स्वगत भेद शून्यं यत् ब्रह्म तस्य सप्तब्रह्मणः। प्राप्त्युपायः प्राप्तेः उपायः प्राप्त्युपायः प्राप्तिसाधनम् उपायः साधनम्। तर्हि प्राप्तिसाधनं किमस्ति? तर्हि उच्यते तस्य सप्तब्रह्मणः प्राप्तेः उपायः प्राप्तिसाधनं वेदः। वेदः अस्ति। सप्तब्रह्मणः प्राप्त्युपायः कः अस्ति? वेदः। तदेव उक्तम्।
प्राप्त्युपायो अनुकारश्च प्राप्ति साधनमपि वेदः। और अनुकारः अर्थात प्रतिमा मूर्ति, मूर्ति अपि शब्द ब्रह्मणः साक्षात् मूर्ति वेदः वर्तते। शब्द ब्रह्मणः अनुकारः प्रतिमा कः अस्ति तर्हि अनुकारः प्रतिमा मूर्ति वेदः अस्ति। तो प्राप्ति साधनमपि वेदः अनुकारोऽपि वेदः। तदेव उक्तं कि प्राप्त्युपायोऽनुकार तस्य शब्द ब्रह्मणः प्राप्ति साधनं प्राप्त्युपायः अनुकारः प्रतिमा च वेदः वर्तते। एकोप्यनेक वर्तमेव समाम्नातः पृथक पृथक महर्षि वेदः प्रतिपादितः। तो एकोपि महर्षि दृष्टः जः वेदः वेदस्य कश्चन कर्ता नास्ति। वेदः अपौरुषेयः। वेदस्य अस्मर्ता ऋषि वर्तते। वेदस्य स्मर्तारः ऋषयः वर्तन्ते, न तु वेदस्य कर्तारः ऋषयः। तर्हि महर्षिभिः महान्तश्च ते ऋषयः इति महर्षयः तैः महर्षिभिः। तो महर्षिभिः वेदः प्रतिपादितः। तस्य शब्द ब्रह्मणः प्राप्त्युपायः अनुकारश्च महर्षिभिः वेदः प्रतिपादितः। स च वेदः एकोपि एक एव स वेदः वर्तते। एकोप्यनेक वर्तमिव स यद्यपि स वेदः एकः ब्रह्मणः सकाशात् प्रथमस्तावत् एक एव वेदः समागतः। अनन्तरं पूर्वं साक्षात् ब्रह्मणः सकाशात् केवलम् एकः वेदः ऋग्वेदः समागतः, वेद एव समागतः। अनन्तरं ऋग्वेद रूपेण, यजुर्वेद रूपेण, सामवेद रूपेण, अथर्ववेद रूपेण पृथक पृथक समाम्नातः कथितः महर्षिभिः। कथित इत्यस्य कर्ता महर्षिभिः इति अनुक्त कर्ता वर्तते। यतो हि कर्मणि प्रत्ययः। कर्मणि प्रत्ययः कथितः इत्यत्र कर्मणि प्रत्ययः तर्हि कर्मवाच्यमस्ति। अकर्मवाच्य स्थले कर्ता अनुक्तो भवति। कर्ता अनुक्तो भवति तर्हि अनुक्ते कर्तरि तृतीया। अतः महर्षिभिः इत्यत्र तृतीया विभक्तिः। तर्हि महर्षिभिः एकोपि वेदः ज ब्रह्मणः शब्द ब्रह्मणः प्राप्त्युपायः अनुकारः ज वेदः स एकोपि एक एव, तथापि पृथक पृथक समाम्नातः आम्नातः कथितः, सम्यक् कथितः इति अस्य श्लोकस्य अर्थः। ब्रह्मणः प्राप्तिः का अस्ति तर्हि ब्रह्मणः प्राप्तिः ममाहम् इत्यहंकार ग्रंथि समतिक्रम मात्रं ब्रह्मणः प्राप्तिः। ब्रह्मणः प्राप्तिः का अस्ति तर्हि ब्रह्मणः प्राप्तिः तर्हि उच्यते ब्रह्मणः प्राप्तिः अस्ति ममाहम् इत्यहंकार ग्रंथि समतिक्रम मात्रम। ममाहम इत्यहंकार ग्रंथि वर्तते। ग्रंथि तस्य ग्रंथे निवृत्ति समतिक्रम मात्रम निवृत्ति। समतिक्रम मात्रम इत्यस्य अर्थः निवृत्ति। तर्हि ग्रंथ समतिक्रम मात्रम ग्रंथ निवृत्ति। तर्हि ग्रंथ निवृत्ति ब्रह्मणः प्राप्ति। पुनः एक बारं वच्मि स्पष्ट प्रतिपत्त्यर्थं भवतां सम्यक् अवबोधो भवेत् इति एतदर्थं पुनः वच्मि। ब्रह्मणः प्राप्ति का अस्ति ते ब्रह्मणः प्राप्ति ममाहम् इत्यहंकार ग्रंथि समतिक्रम मात्रम। समतिक्रम मात्रम इत्यस्य अर्थः वर्तते निवृत्तिः। कस्य निवृत्तिः? ग्रंथ निवृत्तिः। ग्रंथि कथमस्ति
तर्हि ममाहम इत्यहंकार ग्रंथि वर्तते, अर्थात मम ममता अहंता इति ग्रंथि अस्ति। यदि ममत्वम आगच्छति, अयम किमपि वस्तु अस्ति, इदम किमपि वस्तु अस्ति, अयम कश्चन पदार्थ वर्तते, तै पदार्थै सह तेन पदार्थेन वा सह तेन वस्तुना सह यदि ममता भविष्यति, ममत्वं भविष्यति, तर्हि तेन बंध जायते, बंधनं जायते। अतः एवमेव अहंता ममत्वं, यदि ममत्वम् आगच्छति, अयं मदीयः पुत्रः, पुत्रेण साकं ममता जायते, ममत्वं जायते, तर्हि तेन बंधनं भवति। तर्हि ममता ममत्वं यदस्ति तेन बंधनं भवति। तर्हि ममत्वरूपा जागृति वर्तते, तस्याः निवृत्तिः ब्रह्मण प्राप्ति। यदि ममत्व निवृत्तिः, अहंतु एवमेव अहंतु निवृत्तिः, अहंता अस्ति अर्थात अहम करोमि, मया कृतम् इत्यनेन प्रकारेण अहंतायाः बोधो भवति, अहंत्वस्य बोधो भवति। यदि अहंत्वस्य बोधो भविष्यति, अहंतायाः यदि ज्ञानं स्यात् पुरुषेषु, तर्हि ग्रंथि जायते, बंधनं जायते। अहम करोमि, मया क्रियते। यदि अहम न स्याम, वयं वा न स्याम, तर्हि इदं कार्यं न स्यात् इति एतादृशं यत् अहंत्वम् अस्ति, एतादृशी या अहंता वर्तते, तेन बंधनं जायते। अतः अहंतायाः अपि निवृत्तिः, अहंतरूप ग्रंथि निवृत्तिः आवश्यकी। अहंतरूप ग्रंथि समतिक्रम मात्रम अर्थात निवृत्ति आवश्यकी वर्तते। तर्हि ममाहम इत्यहंकार ग्रंथि अतः निवृत्ति, ग्रंथि निवृत्ति ब्रह्मण प्राप्ति। यदि ग्रंथ ममाहम इत्यहंकार ग्रंथे निवृत्ति भविष्यति, तर्हि ब्रह्मण प्राप्ति भविष्यति, नास्ति संदेहः इति उच्यते। ब्रह्मण प्राप्ति अस्ति। ब्रह्मण प्राप्ति उच्यते अग्रे ब्रह्मकांडे एव वर्त्यर्ण्या प्रतिपादयिष्यते। तत्र उक्तं, तत्र उच्यते अभिप्रयोक्तुरात्मानं शब्दमन्तरवस्थितं प्राहुर्महान्तं ऋषभं येन सायुज्यमिष्यते। प्रयुक्तुः उच्चारयितुः आत्मानं अंतर्यामिनं प्रयोक्तुरात्मानं अभिप्रयोक्तुरात्मानं शब्दम महांतम शब्दम व्यापकी भूतम शब्दम ऋषयः व्यापकी भूत हृदय से विराजमानः यः शब्दः वर्तते, स्फोटात्मकः यः शब्दः, ज्ञान रूपात्मकः यः शब्दः, तेन शाकं सायुज्यमिष्यते। तेन शाकं वैयाकरणाः सायुज्यम् इच्छन्ति। तर्हि स्फोटात्मकः यः शब्दः वर्तते, ज्ञानरूपः यः शब्दः, तेन सह सायुज्यम् इच्छन्ति वैयाकरणाः। अतः व्याकरणाध्ययनेन मोक्ष प्राप्तिर्भवति इत्यपि व्यज्यते, इत्यपि प्रतिपाद्यते। व्याकरणेन मोक्ष प्राप्ति, तर्हि भावः स्पष्ट एव।
यत् तस्य शब्द ब्रह्मण प्राप्ते उपाय प्राप्ति साधनम अनुकार प्रतिमा वेद एव वर्तते और स च वेद यद्यपि एक एव वर्तते तथापि महर्षि पृथक पृथक समाम्नातः कथितः अनेक रूपेण कथितः। इदानीं जिज्ञासा भवति यत् यदि भेदाः वर्तन्ते, यदि अनेकधा अनेक रूपेण वेदस्य परिकल्पनमस्ति तर्हि अनेक कर्मत्वं स्यात्। कर्मभेदः वेदभेदेन कर्मभेदः, तर्हि कर्मभेदासु तदानीम् उच्यते कि वेदभेदेन शाखाभेदेन वा कर्मभेदो न जायते इति एतत् प्रतिपादयितुम् अग्रिमं श्लोकं लिखति भर्तृहरिः। भर्तृहरिः वदति अग्रिमं श्लोकम्। अग्रिमः श्लोकः कः? तदानीम् उच्यते कि भेदानां बहुमार्गत्वं कर्मण्येकत्र चाङ्गता शब्दानां यत् शक्तित्वं तस्य शाखा सुदृश्यते। भेदानां बहुमार्गत्वं तस्य वेदस्य भेदानां बहुमार्गत्वं अभ्यासोपायाः अनेके सन्ति। बहुमार्गत्वम् इत्यर्थ अर्थात अभ्यासोपायाः अनेके वर्तन्ते। तर्हि भेदानां बहुमार्गत्वं बहुमार्गत्वं यद्यपि वर्तते तथापि यद्यपि भेदानां बहुमार्गत्वम् इत्यस्य अयं भावः यत् अभ्यासोपायाः पदपाठः जटापाठः क्रमपाठः घनपाठः इत्यादि क्रमेण अष्टौ विकृतयः प्रोक्ताः। अभ्यासोपायाः अष्टौ प्रतिपादिताः सन्ति। तर्हि भेदानां बहुमार्गत्वम् अथवा बहुमार्गत्वम् इत्यस्य बहुशाखात्वं। भेदानां बहुशाखात्वं बहव्यः शाखाः सन्ति। वेदस्य बहव्यः शाखाः वर्तन्ते। यथा 100 अध्वर्युशाखा, 21 भावृच्यं, 9 अथर्वणः इत्यनेन प्रकारेण 100 अध्वर्युशाखा, सहस्रवर्तमासां वेद, 21 भावृच्यं, 9 अथर्वणः इत्यनेन प्रकारेण भेदानां बहुमार्गत्वं बहुशाखात्वं वर्तते। वेदस्य बहुशाखात्वं वर्तते। तर्हि बहुशाखात्वं वर्तते। यदि बह्व्यः शाखाः सन्ति तर्हि शाखाभेदेन अथवा पाठभेदेन कर्मभेदो भी स्यात्, क्रियाभेदो भी स्यात्। तदानीम् उच्यते नहीं, क्रियाभेदः कर्मभेदः नास्ति। एक कर्मण्येकत्र चाङ्गता अर्थात एकत्र एकस्मिन् इति एकत्र सप्तम्या स्थल इत्यनेन त्रल प्रत्यय। तो एकत्र माने एकस्मिन् स्थले एकस्मिन् कर्मणि एकस्मिन् कार्ये अंगता उपकारकता उपकार्य उपकारक भावः एकस्मिन् कर्मण्येव वर्तते। अर्थात सर्वासां शाखानां एकस्मिन् कर्मण्ये उपयोगिता वर्तते। एकस्मिन् कर्मण्येव विनियोगः भवति। समे सर्वासामपि शाखानां एकस्मिन् कर्मणि विनियोगः भवति। एकस्मिन् कर्मण्येकत्र चाङ्गता इत्यस्य अयम् अर्थः। अर्थात एकस्मिन् कर्मण्येव अंगता वर्तते, उपकारकता वर्तते। उपकार्योपकारक भावः
एकस्मिन् कर्मण्येव वर्तते। कर्मण्येकत्र चांगता अर्थात एकम यज्ञ कर्म क्रियते तस्मिन् एकस्मिन् यज्ञ कर्मणि सर्वेषां वेदानां ऋग्वेदस्यापि आवश्यकता भवति, यजुर्वेदस्यापि आवश्यकता भवति, सामवेदस्यापि आवश्यकता भवति, अथर्ववेदस्यापि आवश्यकता भवति। पदजटादिरूपेण अभ्यस्ता नाम वेदानाम आवश्यकता भवति। सर्वासां प्रायः सर्वासां शाखानाम् अपि उपकारकता वर्तते। एकस्मिन् कर्मणि कर्मण्येकत्र चांगता इत्यस्य अयं भावः। तर्हि उच्यते यदि एकस्मिन् कर्मणि अंगता वर्तते, सर्वासां शाखानाम् एकस्मिन् कर्मणि उपकार्य उपकारक भावः वर्तते, तर्हि शाखा भेदः कथं? किं निबन्धनं शाखा भेदः? तदानीम् उत्तरार्धेन उत्तरं ददाति। अस्य प्रश्नस्य उत्तरं दातुम् एव लिखति कि शब्दानां यत् शक्तित्वं तस्य शाखासु दृश्यते, तस्य वेदस्य या शाखा सन्ति तासु शाखासु एव शब्दानां यत् शक्तित्वं दृश्यते। यत् शक्तित्वं वा अर्थात नियत सामर्थ्यं दृश्यते, नियत शक्तित्वं दृश्यते। यत् शक्तित्वम् इत्यस्य नियत शक्तित्वं, निश्चित शक्तित्वं, बोधजनकत्वम् इति यत् शक्तित्वम् इत्यस्य अर्थः वर्तते। अर्थः अयं भावः शब्दानां यत् शक्तित्वम् इत्यस्य यथा नियता शक्ति, यथा अर्थात नियता व्यापिका शक्ति जेसां ते यत् शक्तयः, अन्य पदार्थ शब्द वर्तते। यथा नियता व्यापिका शक्ति जेसां शब्दानां ते शब्दा यत् शक्तयः शब्दा, यत् शब्दयः और तस्य भावः शक्तित्वं, यत् शक्तित्वं। तस्य शब्दानां यत् शक्तित्वं नियत सामर्थ्यं, बोधजनकत्व रूप सामर्थ्यं, अर्थात शब्दानां यादिशं सामर्थ्यं, यादिशं सामर्थ्यं अर्थात जादिशं अर्थबोधजनकत्वं यस्यां शाखायां प्रतिपादितं दृष्टं वा दृष्टं प्रतिपादितं वा तादृशम् एव शक्तित्वं शब्दानां तस्य शाखासु, तस्य वेदस्य शाखासु दृश्यते। अर्थात जेन स्वरेण अथवा जेन अर्थ रूपेण यस्यां शाखायां जे मंत्रा परिकल्पिता सन्ति तेषां मंत्राणां तादृशमेव अर्थबोधजनकत्वं वर्तते। तस्यां शाखायामेव तादृशम् अर्थबोधजनकत्वं वर्तते। यादिशम् अर्थबोधकल्पनं, जादिशम् अर्थबोधजनकत्व रूप कल्पनं, जादिशम् अर्थबोधजनकत्वं जासां शाखानां शब्दानां दृष्टं तादृशमेव अर्थबोधजनकत्वं तस्यामेव शाखायामेव तस्यामेव शाखायां तादृशम् अर्थबोधजनकत्वं तत्रैव भवति। तस्यामेव शाखायां तादृशम् अर्थबोधजनकत्वं भवति। अन्यत्र तादृशं बोधजनकत्वं न दृश्यते इति शब्दानां यत् शक्तित्वं तस्य शाखासु दृश्यते इत्यस्य अयम् अर्थः। अयं भावः एकं सूत्रमस्ति सीमस्य अथर्वणे अन्त उदात्तः। अर्थात सीम शब्दस्य अथर्ववेदे सीम शब्दः अन्तः उदात्तो भवति। सीम शब्दस्य मकारोत्तरवर्ती जकारः स अकारः उदात्तः भवति कुत्र? अथर्वणे, अथर्ववेदे।
तर्हि अथर्वादन्यत्र सिमत शब्दस्य अन्तोदात्तत्वं न दृश्यते। अन्तोदात्तविशिष्टः च अन्तोदात्तविशिष्टः यः सिम शब्दः स च सिम शब्दः अथर्ववेदे एव परिकल्पितः। यदि अन्तोदात्त विशिष्टेन सिम शब्देन बोधः क्रियते तर्हि अथर्ववेदे एव तादृशस्य अर्थस्य बोधो भविष्यति, अन्यत्र न भविष्यति। सिमस्य अथर्वणे अन्त उदात्तः। एवमेव देवसुम्नयोर् यजुषि काठके कैच प्रत्यय कृते देवायन्तः सुम्नायन्तः कैच प्रत्ययो भवति। देव शब्दात् कैच प्रत्ययो भवति, सुम्न शब्दात् कैच प्रत्ययो भवति। तर्हि कैच प्रत्यय यकारः अवशिष्यते। तद्देव य सुम्न य इत्यवस्थायां सूत्रम् आगच्छति। किं सूत्रं? देव सुम्नयोर् यजुषि काठके। यजुर्वेदस्य काठक शाखायां काठके किं भवति? कैच प्रत्यय परे देव शब्दस्य दीर्घो भवति, सुम्न शब्दस्य दीर्घो भवति। तर्हि देवायन्तः सुम्नायन्तः अर्थात यजुषि काठके एव सुम्नायन्तः देवायन्तः इति प्रयोगो भवति। अन्यत्र तावत् दीर्घ न दृश्यते। आकार विशिष्ट प्रयोग न करणीयः। आकार विशिष्ट यः प्रयोगः स च प्रयोगः यजुषि काठके एव भवति। यदि यजुषि काठके आकार विशिष्टेन अर्थबोधः कार्यते तर्हि तादृशस्यैव शब्दस्य दीर्घीभूतस्यैव शब्दस्य यजुषि काठके एव साधुत्वं। साधुत्वम अर्थात किं नाम साधुत्वम? पूर्णजनकतावच्छेदक धर्म विशेष साधुत्वम पूर्णजनकत्वम आगच्छति। पूर्णजनकतावच्छेदक धर्म विशेष रूपम साधुत्वम भवति। तर्हि पूर्णजनकता अभ्युदय हेतुता तत्रैव आगच्छति। यजुषि काठके एव दीर्घे सति यजुषि काठके एव पूर्णजनकताभ्युदय हेतुता सुम्नायन्तः देवायन्तः इति शब्दे आगच्छति, अन्यत्र नागच्छति इति भावः। तदेव लिखितं कि शब्दानां यत् शक्तित्वं तस्य शाखासु दृश्यते। अस्तु, अद्य एतावदेव उक्त्वा विरमामि। नमो नमः। धन्यवादः।